श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री रंगनाथ पादुका सहस्रम कांचन पत्तदिः द्वाविंशी कल्याण प्रकृतिं वन्दे भजन्तीं कांचन श्रियं पदार्हां पादुकां शौरेः पदयेव निवेशितां कल्याण प्रकृतिं वन्दे भजन्तीं कांचन श्रियं पदार्हां पादुकां शौरेः पदयेव निवेशिताम् मधुचित्तनुकान्तितस्कराणां जलदानाम् अभयं विधातु कामा जपलेव तदङ्घ्रिमाश्रयन्ती भवती काञ्चन पादुके विभाति निकर्षीकृतरम्य कृष्णरत्ना भवती काञ्चन सम्पदं व्यनक्ति परिपुष्यति पादुके यदीक्षा सहसा नः समलोष्ट काञ्चनत्वम् सुरभिर्निगमै समग्र कामा कनकोत्कर्षवती पदावनित्वम् दिशसि प्रतिपन्न माधव श्रीर् अनिशोन्निद्रमशोक वैभवं नः सतिवर्णगुणे सुवर्ण जातेः जगति ख्यातमसौरभादवर्णम् श्रुतिसौरभशालिना स्वहेम्ना भवती शौरिपदावनि व्युधास्तत् प्रतिपन्नमयूरकण्ठधाम्ना परिशुद्धेन पदावनि स्वकेन कमलास्तनभूषणोचितं तद् भवती रत्नमलङ्करोति हेम्ना कान्त्या परं पुरुषम् आपृणकात् सुवर्णं कर्तुं क्षमा त्वमसि काञ्चन पादरक्षे अन्यादृशीं दिशसि या विनतस्य दूरात् आरग्वदस्तबकसम्पदमिन्दुमौलेः चन्द्राकृति कथमकल्पयता तदानीं वैमानिकप्रणयिनी वदनाम्बुजानां विक्रान्तिकालविततेन निजेन धाम्ना बालातपं बलिविमर्दन पादुके त्वं लेभे तदा प्रभृति नूनमियं भवत्याः कान्त्या कवेरतनया कनकापघात्वम् यावन्मुकुन्द पदहेम पदावनित्वं पुण्यं विभूषितवती पुलिनं तदीयं चित्रं सरोजनिलया सहितस्य शौरेः वासोचितानि चरणावनि संविदत्सोः सद्यो विकासम् उपयान्ति समाधिभाजाम् चन्द्रातपेन तव मानस पंकजानि त्वय्येव पादमधिरोप्य नवं प्रवाहं नाते पदावनि निशामयितुं प्रवृत्ते आत्मीय काञ्चन रुचा भवती विदत्ते हेमारविन्द भरिताम् इव हेम सिन्धुम् विहरति पुलिनेषु त्वत्सखे रङ्गनाथे कनकसरिदियं ते पादुके हेमदाम्ना वहति सलिलकेली स्रस्तचोलावरोध स्तनकलशहरिद्रा पङ्कपिङ्गामवस्तां सुरभिनिगमगन्धा सौम्यपद्माकरस्ताम् कनककमलिनीव प्रेक्ष्यसे पादुके त्वं भ्रमर इव सदा त्वां प्राप्तनानाविहारः शतमकमणिनील सेवते शार्ङ्गधन्वा कनकरुचिरवर्णां पादुके सह्य सिन्धुः
श्रियमिव महनीयां सिन्धुराजस्य पत्नी स्वयमिह सविदस्ता सौम्यजा मातृयुक्ताम् उपचरति रसेन त्वाम् अपत्याभिमानात् अनुकलम् उपजीव्या दृश्यसे निर्जराणाम् त्रिपुरमतनमौलौ शेखरत्वं ददासि प्रतिपदमधिगम्य प्राप्तशृङ्गासि शौरेः तदपि चरणरक्षे पूर्णचन्द्राकृतिस्त्वं कनकमपि तृणम्ये मन्वते वीतरागाः तृणमपि कनकं ते जानते त्वत्प्रकाशैः मधुरिपुपदरक्षे यत्त्वदर्थोपनीतान् परिणमयसि हैमान् देवि दुर्वाङ्कुरादीन् विशुद्धिमधिगच्छति ज्वलनसङ्गमात् काञ्चनम् विदन्ति च जगन्ति तन्न खलु तद्विपर्यस्यति कथं कनकपादुके कमललोचने साक्षिणी त्वयैव परिशुद्धता उत भुजोऽपि जागट्यते तारासङ्गप्रथितविभवां चारुजाम्बूनदाभाम् त्वामारूढस्त्रिदशमहितां पादुके रङ्गनाथः सञ्चारिण्यां सुरशिखरिण्यस्तस्तुषामेकलायां दत्ते मत्तद् विरदपतिना साम्यकक्ष्यां समीक्ष्याम् कनकरुचिरा काव्यख्याता शनैश्चरणोचिता श्रितगुरुबुधा भास्वद्रूपा द्विजाधिपसेविता विहित विभवा नित्यं विष्णोपदे मणिपादुके त्वमसि महति विश्वेशां न शुभा गृहमण्डली प्रज्वलित पञ्जहेतिर्हिरण्मयीं त्वां हिरण्यविलयार्हः आवहतु जातवेदा श्रियमिव न पादुके नित्यम् प्रज्वलित पञ्जहेतिर्हिरण्मयीं त्वां हिरण्यविलार्याः विलयार्हः आवहतु जातवेदास् श्रियमिवं न पादुके नित्यम् इति श्रीरङ्गनाथपादुका सहस्रे काञ्चन पत्तदिः द्वाविंशी।